योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं नमो भगवते पुरुषाय तुभ्यं श्री गुरुभ्यो नमः वंदे संस्कृत मातरम सर्वेषां शुभ सायं नमांसि किंचित् पूर्वतन अवधौ यत् प्रवृत्तं तदुक्त्वा अग्रे पश्यामः अस्तु मुद्रांगुलीय अंगुलीय दर्शनं विना मालविकायाः मोचनं न करणीयमिति धारिण्य आदिष्टम् किन्तु विदूषकः सर्पदंशनतंत्रेण तन्मुद्रिकां कथमपि प्राप्य मालविका बकुलावलिकयोः मोचनं कृतवान् इदानीं द्वे अपि समुद्रगृहे स्तः तत्रैव विदूषकः महाराजेन सह तत्रैव आगच्छति अनन्तरं बकुलावलिका तत्र महाराजस्य चित्रमिति न वदति एवं प्रणम इति वदति मालविका महाराजः साक्षात् तत्र अस्ति इति चिन्तयित्वा प्रणमति अनन्तरं तत्र नास्ति इति ज्ञात्वा तस्याः मुखं विषादपूर्णं भवति तद्दृष्ट्वा महाराजः अतीव सन्तुष्टः भवति यथा सूर्योदये कमलपुष्पं विकसति सूर्यास्ते सूर्यस्य अनुपस्थितौ यथा तत् म्लानं भवति तथैव मालविकायाः मुखकमलं क्षणात् समवस्था एवमेव अवस्थाद्वयमपि वहति इति वदति बकुलावलिका वदति नन्वेष चित्रगतो भर्ता सा वञ्चनं वञ्चयसि इति वदति मालविका अतः एषा वदति अहं केवलं भर्ता इति उक्तवती अत्र आगतः वा चित्रगतः वा तत् किमपि न उक्तवती एवं यस्मिन् अर्थे वदति उभे तत्रैव तत्र चित्रं प्रतिकृतिः भावचित्रम् आसीत् तत्र प्रणमतः मालविका तथा स्वस्याः महाराजस्य दर्शनेन किं जातम् इति वदति हला तदा सम्मुखस्थिताहं भर्तूरूपदर्शनेन तथा न वितृष्णास्मि यथा अद्य विभावितः चित्रगतदर्शनः एव भर्ता पूर्वं यदा अहम् अशोकदोहदसमये महाराजं साक्षात् पुरतः मिलितवती तदा लज्जाकारणेन अहं तस्य रूपदर्शनं सम्यक् न कृतवती किन्तु इदानीं तथा न वितृष्णास्मि अद्य तदा किं करोमि पुनः द्रष्टुम् इच्छामि एवम् अनेकाः भावनाः आसन् किन्तु इदानीम् अद्य वितृष्णास्मि मम अहम् आतृप्ति दृष्टवती विभावितः चित्रगतदर्शन एव भर्ता इत्युक्ते अहं सम्यक् तस्य दर्शनं प्राप्तवती इति वदति विदूषकः एतत् श्रुत्वा श्रुतं भवता अत्र भवत्या दृष्टो यथा चित्रेण तथा दृष्टो भवान् इति मन्त्रितम् सः विदूषकः किञ्चित् हास्यं कर्तुम् इच्छति तस्य कार्यमेव तत् खलु श्रुतं भवता महाराज भवान् श्रुतवान् वा अत्र भवत्या इत्युक्ते मालविकया दृष्टः
यथा चित्रे न तथा दृष्टः अत्र भवत्या दृष्टः यथा चित्रे न तथा दृष्टः भवान् इत्युक्ते इदानीं चित्रे यं पश्यन्ति अस्ति सः यदा साक्षात् दृष्टवती तस्य अपेक्षया एषः सुन्दरः इत्युक्ते आतृप्ति अहं दृष्टवती इत्युक्ते तस्याः प्रीतिः भावचित्रदर्शने एव अधिका अस्ति इति एवम् अस्ति अत्र भवत्या दृष्टः यथा चित्रे न तथा दृष्टः भवान् इति मन्त्रितम् एवं तस्याः अभिप्रायः एवम् अस्ति बाडि वेन् शी सा यू इन् द बाडिलि फार्म् नो नो वेन् शी सीस् युवर् पोर्ट्रैट् दिस् इस् मोर् ब्यूटिफुल् देन् वेन् शी सा यू पर्सनलि इन् द बाडिलि फार्म् एवं सा वदति मुधा इदानीं मञ्जूषा इव रत्नभाण्डयौवनगर्वं वहसि मुधे इदानीं मञ्जूषेव रत्नभाण्डयौवनगर्वं वहसि अत्र सन्धयः सन्ति मुधा इत्युक्ते इन् वेन् व्यर्थम् इति मुधा इदानीं मञ्जूषा कीदृशी मञ्जूषा रत्नभाण्डयौवनगर्वमञ्जूषा इव एवं मुधा इति मुधा इदानीं मञ्जूषेव रत्नभाण्डयौवनगर्वं वहसि मञ्जूषा इत्युक्ते यत्र आभरणानि स्थापयामः तत् सा पेटिका कास्केट् वेर् ज्युवेल्स् आर् केप्ट् महाराजं मञ्जूषा इति वदति कथम् अस्ति सा मञ्जूषा रत्नभाण्डयौवनगर्वं सी द कास्केट् दो इट् हेस् वेरि वेल्युबल् ornaments as such the casket has no value tatha maharajasya tasya aashaya kim ityukte bhavatah yovanam va athava guna rashayah kimapi parinamam na janayanti malavikayah upari yatah sa chitram drishtva eva sa santushta asti adika or भवान् मालविकायाः मनसि प्रीतिम् उत्पादयितुम् असमर्थः अत्र as the jewels however valuable they may be they are of no use to the casket since they cannot raise its value raise in value so your good looks are of no use to you as you have failed to create a good impression on your beloved यथा मञ्जूषायाः किमपि तादृशी तादृशं मौल्यं नास्ति केवलम् आभरणेन मौल्यं वर्धते तथा भवान् इति एवं परिहासार्थं वदति तद् महाराजं परिहास सः वयस्यः अतः एवं वक्तुं शक्यते राजा वदति सखे कुतूहलवान् अपि निसर्गशालिनः स्त्रीजनः महाराजः प्रायः एतत् द्वितीय वाक्यं स्त्रीणां विषये यदा वदति पूर्वमपि सः तृतीयाङ्के उक्तवान् आसीत् सखे कुतूहलवान् अपि निसर्गशालीनः स्त्रीजनः निसर्गशाली इत्युक्ते लज्जाशीलाः लज्जा निसर्गस्वभावतः स्त्रीजनः स्त्रियः लज्जावत्यः पश्य तस्य कारणमपि सः वदति कार्त्स्येन निर्वर्णयितुं च रूपम् इच्छन्ति तत्पूर्वसमागतानां न च प्रियेष्वायतलोचनानां समग्रपातीनि विलोचनानि कार्त्स्येन निर्वर्णयितुं च रूपम् इच्छन्ति तत्पूर्वसमागतानां न च प्रियेष्वायतलोचनानां समग्रपातीनि विलोचनानि कार्त्स्न्येन निर्वर्णयितुं च रूपम् इच्छन्ति तत्र सन्द केवलं तृतीयपदे न च प्रियेषु आयतलोचनानां एण्ड् सन्धिः न च प्रियेष्वायतलोचनानां तावदेव अन्वयं वदामि पूर्वसमागतानां रूपं कार्त्स्न्येन निर्वर्णयितुं इच्छन्ति च
आयतलोचनानां विलोचनानि प्रियेषु समग्रपातीनि न च च अनन्त पूर्वमपि योजयितुं शक्यते। पुनरेकवारं वदामि अन्वयम्। पूर्वसमागतानां रूपं कार्ष्ण्येन निर्वर्णयितुं इच्छन्ति च आयतलोचनानां विलोचनानि प्रियेषु समग्रपातीनि च न। अत्र एतद् अर्थं वदामि। पूर्वसमागतानां इत्युक्ते पूर्वं पूर्वम् इत्युक्ते प्रथमम् इति अर्थः। अत्र पूर्वसमागतानां प्रथमसमागमे दृष्टानां रूपं कार्ष्ण्येन निर्वर्णयितुं, निर्वर्णना इत्युक्ते सम्यक् द्रष्टुम् इति। प्रथमसमागमे मम रूपम् इति तस्य आशयः, रूपं कार्ष्ण्येन निर्वर्णयितुं च इच्छन्ति स्त्रियः। किं स्त्रियः इत्युक्ते अत्र एषा मालविका प्रथमसमागमे प्रथममेलने मम रूपं कार्ष्ण्येन सम्पूर्णतया साकल्येन निर्वर्णयितुम् अवलोकयितुम् अत्र इच्छन्ति इति किमर्थम् अस्ति इत्युक्ते आयतलोचनानाम् एवं बहुवचने अस्ति। अतः अत्र मालविका इति स्वीकुर्मः चेत् मालविका प्रथममेलने मम रूपं सम्पूर्णतया परिपूर्णतया अवलोकयितुम् इच्छति स्म, तथापि आयतलोचनानां विलोचनानि। आयतलोचना एतत् सुन्दरस्त्रीणां विशेषणम्। आयत इत्युक्ते दीर्घ, दीर्घलोचनं। तत्र अन्यदेकमपि कारणमस्ति, तद् आकर्णदीर्घनयनम् इति सौन्दर्यलहर्यामपि भवति। आकर्णदीर्घनयनम् इत्युक्ते तद् कर्णः नेत्रं कर्णपर्यन्तं विस्तृतं विशालम् अस्ति इति। तस्य अर्थः कः इत्युक्ते यदा कटाक्षेण सुन्दर्यः पश्यन्ति, द सैड् ग्लान्स् इट् इट् अपियर्स् इट् सीम्स् एस् इफ् इट् इस् टचिङ्ग् द इयर्, दट्स् अ मार्क् आफ् ब्यूटि, आयतलोचनम्। अतः आयतलोचनानां विलोचनानि दीर्घलोचन दीर्घलोचनयुतसुन्दरीणां विलोचनानि नेत्राणि प्रियेषु समग्रपातिनि न। प्रियेषु प्रियजनेषु प्रीतिपात्रेषु समग्रपातिनि, लज्जां विना साक्षात् ऐ टु ऐ काण्टाक्ट् एवं कर्तुं न शक्नुवन्ति। अत्र बहुवचने वदति, स्त्रीणां विषये वदति, केवलं मालविका इति नाम न सूचयति। अत्र उपजातिच्छन्दः आयतलोचनानां विलोचनानि प्रियेषु समग्रपातिनि न। समग्रपात इत्युक्ते कम्प्लीट्लि, दे काण्ट् कास्ट् देर् ऐ ग्लान्सस् डैरेक्ट्लि आन् देर् बिलोवेड् इवन् दो दे वाण्ट् टु डू दट् बिकास् दो वेरि वेल् दे वाण्ट् टु हाव् दट् डू दट्। तत्र कारणानि, महाराजः यथा स्त्रीणां मनः अतीव सम्यक् जानाति इव सः वदति। तत्र कारणम् एवं किमपि भवति, मालविकायाः विषये किं भवति, सा तु तस्याः मनसि बहुविधभावनाः सन्ति। यतः सा स्वस्याः राज्ये, सा तु राजकुमारी आसीत्, ततः मार्गमध्ये चोरैः वा आक्रमणकारैः आक्रान्ता, इदानीं धारिण्याः अन्तःपुरे अस्ति, स्वस्याः भूतकालस्य घटनाः सा स्मरति, अनन्तरं भविष्यति पुनः मम का वा स्यात् इति तथापि अस्ति। अतः यदा सन्तोषकरः अवकाशः लब्धः अस्ति तदापि तस्याः मनसि भूत भविष्यति, भविष्यत् विषये विषययोः मध्ये
किमपि चिन्तयन्ती अस्ति तथा एंड शी इज वेरी वेरी शी इज इन अ फिट ऑफ टू मच ऑफ एक्साइटमेंट एंड एट द सेम टाइम वरीड अबाउट हर पास्ट एंड कमिंग फ्यूचर अतः एतादृश एतादृशम् अभवत् इति समर्थयति मालविकायाः चित्रं दृष्ट्वा यथा वदति सा अहम् आतृप्ति दृष्टवती इति तस्य कारणं के तथा न वदतु मम विषये सा न तस्याः प्रीतिः एव अस्ति किन्तु यदा सम्मुखः भवामि तदा द्रष्टुं सा न शक्नोति कारणानि अनेकानि सन्ति इति अत्र वदति अत्र एकैकस्मिन् पद्ये अहं तु केवलं साधारण अर्थं वदामि पुनः पुनः तत् पठामः चेत् मनुष्य स्वभाव चित्रणमपि एकैक पात्रस्य वाक्यद्वारा कालिदासः तथा अत्र योजयति अनन्तरं पुनः मालविका बकुलावलिकयोः तृतीय अंके यथा आसीत् मध्ये किञ्चित् राजा विदूषक तयोः संभाषणं पुनः बकुलावलिका मालविका एवमेव द सीन गेट्स चेंज्ड एंड द फोकस बिकॉज तेषु दिनेषु प्रायः दट फोकसिंग लाइट दट स्पॉटलाइट आसीत् वा न वा न जाने किंतु प्रायः प्रेक्षकाणां लक्ष्यं ते यदा वदन्ति लाइक स्पीकर्स व्यू इति भवति खलु तथा यदा मालविका वदति सर्वे मातामेव पश्यन्ति कैशेषत् परिवृत्तवदना भर्त्रा स्निग्धया दृष्ट्या निध्यायते का अत्र मन्दं पठामि यदि भवतां समीपे पाठ्यमस्ति अङ्कनीं स्वीकृत्य एक कामा तत्र स्थापयतु यत्र यत्र सन्धिः अस्ति का एषा ईषत् परिवृत्तवदना पदत्रयम् अस्ति अत्र कैशेषत् परिवृत्तवदना यदा पदच्छेदं कुर्मः तदा अर्थः सुलभः भवति का एषा ईषत् परिवृत्तवदना भर्त्रा स्निग्धया दृष्ट्या निध्यायते भर्ता भर्ता कः अग्निमित्रः भर्त्रा अग्निमित्रेण येषा स्निग्धया दृष्ट्या निध्यायते स्निग्धया प्रीति स्नेहपूर्वक स्नेह इत्युक्ते तत्र प्रीतिः एव प्रीतिपूर्वकदृष्ट्या अवलोकनेन निध्यायते सा एव विलोक्यते अनन्तरम् ईषत् परिवृत्तवदना येषा का ईषत् इत्युक्ते किञ्चित् परिवृत्त शी हेस् टर्न्ड् हर् फेस् इट् इस् टिल्टेड् अ लिटिल् ईषत् इस् लिटिल् ईषत् परिवृत्तवदना का एषा बकुलावलिकां पृच्छति सा तु इरावती नन्वियं पार्श्वगता इरावती बकुलावलिका ननु इयम् एषा तु अस्माकं अग्निमित्रस्य द्वितीयराज्ञी इरावती इति वदति भवतां मनसि प्रायः एषः संशयः आगच्छेत् पूर्वमेव सा इरावतीं दृष्टवती खलु इति तत्र कारणम् एवम् अस्ति सा तु केवलं धारिण्याः अन्तःपुरे एव अस्ति नाट्याचार्यस्य नाट्यगृहं सा गच्छति अथवा सा गणदासः एव आगत्य पाठयति वा तद् न जानीमः किन्तु अन्तःपुरे प्रायः महाराजस्य पत्नीद्वयविषये अत्र उक्तं बह्व्यः आसन् इत्यपि श्रूयते अनन्तरं सर्वासां विषये सा न जानाति अत्र आगत्य किञ्चित् केचन मासाः जाताः अत्रैव अस्ति धारिण्याः अन्तःपुरे तद्दिने किम् अभवत् इरावती तु अतीव कुपिता आसीत् तत्पूर्वं यदा महाराजः आगतः तं तत्र न तस्य प्रतीक्षां न कृतवती मालविका सा तु अशोकदोहन दोहनार्थं तत्र गतवती अतः तदपि अनिरीक्षितम् एव भीत्या एषा तु अतीव कुपिता आसीत् इरावती अतः सा मुखमपि न दृष्टवती
इदानीं चित्रे सुंदरी दृश्यते अनन्तरं महाराजः अपि तस्याः मुखमेव अवलोकयन् अस्ति अतः कुतूहलेन एवं पृच्छति क एषा ईषत् परिवृत्तवदना भर्त्रा अग्निमित्रेण स्निग्धया दृष्ट्या निध्यायते किञ्चित् असूया अपि अस्ति तस्याः वाक्ये स्त्री सहज स्वभावः तत्र मालविका यदा बकुलावलिका वदति ननु इयं पार्श्वगता इरावती अत्रापि ननु इयं नन्वियं हिंसन्धि पार्श्वगता इरावती यत्र आवश्यकं तत्र वदामि नो चेत् सुलभाः एव सन्ति इरावती इति वदति सखी अदक्षिण इव मे प्रतिभाति अदक्षिण इत्युक्ते दक्षिण दाक्षिण्यं नाम तादृश वेरी वेरी पोलाइट कर्चियस बिहेवियर अदक्षिण इव मे प्रतिभाति यः सर्वे देवी जन मुञ्जित्वा एतस्या मुखे बद्धलक्षः अदक्षिणः किञ्चित् लज्जाहीनः तथा यतः बह्व्यः महिलाः सन्ति तत्र सर्वे देवी जनम् उञ्झित्वा इत्युक्ते त्यक्त्वा एतस्या मुखे बद्धलक्षः किमपि निस्संकोचः किञ्चित् संकोचं विना तस्याः मुखमेव कथम् एवं पश्यन्नस्ति बद्धलक्ष्यः तस्याः मुखे एव एतस्य सम्पूर्ण लक्ष्यमस्ति अतः अदक्षिण इव मे प्रतिभाति अनन्तरं तस्याः मनसि एतदपि अस्ति मम विषये एतस्य प्रीतिः अस्ति वा अथवा अहमेव विना कारणं तस्मिन् एवं प्रीतिं प्रकटितवती वा तादृशभावनः यतः इदानीं तु सा धारिण्याः दासी अस्ति सहज अतीव सहज भावनाः बकुलावलिका मनसि एव आत्मगतं चित्रगतं भर्तारं परमार्थं गृहीत्वा असूयति परमार्थम् इत्युक्ते सत्यमिति गृहीत्वा असूयति चित्रगतं भर्तारं चित्रे यं दृष्टवती तं राजानं पर सत्यमेव इरावत्या एव आसक्तः एवं चिन्तयित्वा असूयति तस्याः मनसि तद् सोढुं शक्तिः अथवा इच्छा नास्ति असूयति भवतु क्रीडिष्यामि तावदेतया सा अपि चिन्तयति अस्तु किञ्चिदेव विनोदयामि एतस्याः मनसि किम् अस्ति इति पुनः तया तस्याः मुखेन एव एवं वाक्ये यथा वदति तथा करोमि क्रीडिष्यामि तावत् एतया भर्तृवल्लभा एषा सा वदति एषा तु शी इस् द किङ्ग्स् फेवरेट् भर्तृवल्लभा ओ एषा अस्माकं द्वितीयपत्नी महाराजस्य द्वितीयपत्नी इरावती नाम अतीवसुन्दरी अनन्तरं भर्तृवल्लभा एषा महाराजस्य अतीव प्रीतिपात्रा इति वदति ततः किमिदानीम् आत्मानम् आयासयामि सा स्वयं परावर्तते सा चिन्तयति अस्तु तर्हि किमर्थम् आत्मानम् आयासयामि आयासः किमर्थम् इदानीं महाराजस्य विषये प्रीतिः अस्ति अनन्तरं विरहः अस्ति एतादृशः कोपः अस्ति अनन्तरं कातरः अस्ति एवमेव भिन्नभिन्न अवस्थाः अतः आत्मानं किमर्थम् आयासयामि किमर्थम् एतद् मास्तु एतद् व्यर्थम् इति चिन्तयति सा सूयम् असूया सहितं परावर्तते पराङ्मुख इत्युक्ते चित्रं या पश्यन्ती आसीत् अपरस्मिन् भागे मुखम् एवं परिवर्तयति महाराजस्य इतोपि महान् सन्तोषः यतः अत्र कालिदासस्य किं रङ्गतन्त्रम् अथवा नाटकरचनाकौशलम् इत्युक्ते
मन्दं मन्दं महाराजस्य विषये मालविकायाः मालविकायाः विषये महाराजस्य एवं परस्पर भावनाः अतीव सूक्ष्माति सूक्ष्म भावनाः अपि तेषां वाक्यैः तत् प्रकटीक्रियन्ते पश्य सखे ते सख्यामुखं ते सख्यामुखम् इति विदूषकम् उद्दिश्य वदति पश्यतु तस्याः मुखं मुखम् इति वक्तुम् एवं भवत्याः अपि सखी इदानीं सा भ्रूभङ् पूर्वम् उक्तवती खलु सः उपजाति छन्दः इति उक्तवती भ्रूभङ्गभिन्नतिलकं स्फुरिताधरोष्ठं सासूयमाननमितः परिवर्तयन्त्या कान्तापराधकुपितेष्वनया विनेतुः सन्दर्शितेव ललिताभिनयस्य शिक्षा भ्रूभङ्गभिन्नतिलकं स्फुरिताधरोष्ठं सासूयमाननमितः परिवर्तयन्त्या कान्तापराधकुपितेष्वनया विनेतुः सन्दर्शितेव ललिताभिनयस्य शिक्षा पदच्छेदः भ्रूभङ्गभिन्नतिलकम् एकपदं स्फुरिताधरोष्ठं तत्रापि सासूयमाननमिता परिवर्तयन्त्या कान्तापराधकुपितेषु अनया विनेतुः सन्दर्शिता इव ललिताभिनयस्य शिक्षा तावदेव अन्यत् अधिकं नास्ति अस्तु अन्वयं वदामि भ्रूभङ्गभिन्नतिलकं प्रथमपदं स्फुरिताधरोष्ठं आननं सासूयम् इतः परिवर्तयन्त्या अनया कान्तापराधकुपितेषु ललिताभिनयस्य विनेतुः शिक्षा सन्दर्शिता इव भ्रूभङ्गभिन्नतिलकं स्फुरिताधरोष्ठं आननं सासूयम् इतः परिवर्तयन्त्या अनया कान्तापराधकुपितेषु ललिताभिनयस्य विनेतुः शिक्षा सन्दर्शिता इव तस्य आङ्ग्ल अनुवादं पठामि तदा सारांशः ज्ञायते The king admires Malavika's gestures. एवं सासूयं परावर्तते इति अस्ति खलु तदनन्तरं by her jealous turning away that is her face from the direction the frontal mark इत्युक्ते तिलका that she is wearing by the knitting of the eyebrows that means that has been tilted yada yada bhrubhangah bhavati that will be in the center and that appears like tilted tilaka is furrowed by the knitting of the eyebrows and the lower lip of which is throbbing of which is here Malavika that was exhibited as it were the instruction received from her preceptor in graceful acting when under fits of anger at the fault of a lover एतद् आङ्ग्लपठनस्य अपेक्षया संस्कृतमेव सुलभम् इति मन्ये अत्र पुनः एतस्य मालविका हेस् बीन् लर्निङ्ग् अभिनय गणदासस्य समीपे सा तु पूर्वं प्रथमाङ्के चलितक अभिनयं करणीयम् इति एवं निश्चयः जातः द्वितीय अङ्के सा अभिनयं करोति अतः अतीव निपुणतया सा कृतवती अभिनये तु सा अत्यन्त निपुणा अस्ति अनन्तरम् अण्ड् अत्र किं हर् टर्निङ्ग् अवे हर् फेस् इन् इण्डिग्नेशन् वास् डन् वित् सच् अ ग्रेस् अण्ड् न्याचुरल्नेस् दट् इस् द मेन् थिङ्ग् अत्र
अस्तु एतद् उक्त्वा अनन्तरं वदामि. इट् वास् डन् वित् सच् अ ग्रेस् अण्ड् नेचुरल्नेस् दट् इट् सीम्ड् शी वास् एस् इफ् एक्सिबिटिङ्ग् द इन्स्ट्रक्षन्स् शी हेड् लर्न् फ्रम् हर् टीचर् इन् अभिनय. स एव तात्पर्यार्थ इत्युक्ते मधुराष्टके मधुराधिपतेः अखिलं मधुरम् इति उच्यते. अत्र महाराजस्य मालविका यद्यत् करोति तत्सर्वम् अतीव सुन्दरमेव दृश्यते. अतः एषा किं करोति, सा यद्यत् करोति अभिनयस्य एकः भागः. यथा सा गणदासेन शिक्षितं सर्वं साक्षात् प्रयोगे करोति इव अस्ति इति तस्य आशयः. प्रथमं किं करोति, भ्रूभङ्गभिन्नतिलकम्. इदानीं सा सूया परिवर्तते, पूर्वतनवाक्यं किम् आसीत्, सा सूयं परावर्तते इति आसीत्. इदानीं सा असूया परा. नाटकधर्म विषये कथं सूक्ष्मदृष्टिः कालिदासस्य इति. एषा इदानीं इरावत्याः विषये असूया. महाराजः ताम् अनन्तरं बकुलावलिका अपि वल्लभा इति उक्तवती. अतः तस्याः कोपः अनन्तरम् असूया तत्सर्वम् अस्ति. भ्रूभङ्गः एवं ब्रोस् आर् निटेड्. भिन्नतिलकम् अतः किम् अस्ति, तिलकं भिन्नं, किञ्चित् स्वस्थाने स्वस्थानतः किञ्चित् तद् अन्यत्र गतम् इव दृश्यते. इवन् देर् इस् अ ब्यूटि इन् दट् एस् इफ् इट्स् अ बिट् टिल्टेड्. स्फुरिताधरोष्ठम्, अधरम् इत्युक्ते अधस्तने तत् ओष्ठम्, एवं स्फुरिताधरोष्ठम्. हस् हर् लिप्स् आर् क्विवरिङ्ग्. अधरम् ओष्ठं च, अधरमपि स्फुरति ओष्ठम् अपि स्फुरति. अनन्तरं आननं तस्याः मुखं. सा सूयम् असूया सहितम् इतः परिवर्तयन्त्या. इतः इत्युक्ते चित्र दिशायाः अन्यस्यां दिशायां, टु अदर् सैड् परिवर्तयन्त्या. शी इस् टर्निङ्ग् हर् फेस्. एवं कथमस्ति अनया कान् परिवर्तयन्त्या अनया कान्तापराधकुपितेषु. दट् इस् आक्चुलि नायिका काल्ड् एस् खण्डिता. कान्तापराधकुपिता इस् कान्तः बिलवेड्. अपराधकुपिता हि हेस् डन् समथिङ्ग् दट् हि शुड् नाट् हेव् डन्. तेषु तस्य अपराधेन एषा कुपिता. तादृशी नायिका कान्तापराधकुपिता इस् द नेम् आफ् द नायिका हियर्. कान्तापराधकुपितेषु ललिताभिनयस्य, ललिताभिनय वेन् शी हेस् टु एनाक्ट् द हीरोइन् हू इस् काल्ड् एस् खण्डिता नायिका, हू इस् आङ्ग्री वित् हर् लवर् फार् सम् आफ् हिस् फाल्ट्. तादृशः अस्ति अभिनयः. विनेतुः शिक्षा सन्दर्शिता इति. विनेता कः, तस्य गुरुः गणदासः. शिक्षा सन्दर्शिता इव, एस् इफ् तस्य अभिनये सः यत् शिक्षणं दत्तवान् तत्सर्वम् एषा प्रयोगे कुर्वती इव. कान्तापराधकुपिता इति नायिकायाः कान्तापराधा का भवति, अन्यस्त्रीसङ्गमादिरूपे सः नायकः अन्यस्त्री विषये आसक्तः भवति. एतत् सर्वं गीतागोविन्दकाव्ये तु अत्यद्भुतरूपेण द्रष्टुं शक्नुमः. कृष्णराधयोः सा राधा अष्टनायिका विषयेपि तत्र अस्ति. राधा कृष्णस्य विषये कुपिता अस्ति, कथं सा आचरति एवम्. अत्रापि तादृशमेव चित्रणं. खण्डितनायिका यथा सा तस्याः स्वस्याः भावनां व्यञ्जयति मुखे. अनन्तरम् एतत् करणेन किम्, अभिनयः, यः अभिनयः गुरुमुखेन शिक्षितः. विनेतुः शिक्षा सन्दर्शिता, सम्यक् दर्शिता. शी हेज़् वेल् एक्सिबिटेड्
the feelings that the she has well brought out the feelings of Khandita Naika through all these Bhruvanga Abhinay, Bhruvanga Bhinna Tilaka, Spurita Dharoshta, Asuyaya Parivartayanti, Mukham Parivartayanti, Etat Sarvam Lalita Abhinayha. Tatra Lalityam Api Asti, Saundaryam Api Asti, Kevalam Kopahana, Evam Vadati. Anunaya Sajja Idanim Bhava, Vidushakaha Vadati. Dayan is hard, then it's the right time. So go and propitiate her. Santana Vidanim Shubha Muhurtam Susamayaha Shigram Anunaya Sajja, be ready. Siddhatam Santvayam Kartum Sa Idanim Kupita Asti Asuya Asuya Parasti Yeshaha Eva Suptaha Samayaha Shigram Gachaiti Vadati. Punaha sa chitra visheva chintayanti asti malavika arya gautamopi atraiva sevatayenam. She is angry not only because the king is looking affectionately at Iravati. Arya gautamaha api atraiva sevate enam. Yeshaha gautamaha yaha sarvada dharinyaha prashamsam karoti dharinyaha vachanameva Pramanam athava adhikara vani iti maharajasya samakshe vadati. Sahapi yada maharajaha nissankochaha iravatyaha mukham eva pashyati. Sahapi tatraiva sandrishyate. Prayaha tatha asti chitre. Usually in the palaces we have seen huge portraits where the whole retinue, the king, queen and all subordinates, everybody are there. So atra vidushakaha api asti. Ataha tasya vishaya api etasya kinchit asamadhanam eva. Yeshaha api gautamaha, arya gautamaha, pujya gautamaha api atraiva sevate enam. Enam ityukte maharajam. Yasaha yadyat karoti yeshaha tasya kinchit Maharajasya sarveshu karyeshu prerakaha eva yeshaha. Ataha punaha kinchit kupita punaha sthanantara abhimukhi bhavitum ichchati. Sthanantara abhimukhi ityukte tasmat sthanat anyatra anyasyam deshayam pashyati. Bhavitum ichchati itopi na karoti tata. Tada bakulavalika malavika mrudva sa sthagayati tam. She stops her. Nakhalu kupita idanim tvam ityukte punaha bhavati kupita va purvamapi kupita asi idanim punaha kupita khalu ityukte. She is asking, indeed you are again angry. Yadi chiram kupita manyase chiram, usually I'm not angry for a long time, but if you are accusing me, chiram kupita manyase, that my anger is long lasting. Yesha pratyaniyate kopaha. Astu pashyatu punaha kopaha punaragataha. Again I'm angry. Evam kevalam sakhi kalu malavika bakulavalika tayohu sambhashanena ativa dvayohu matye ativa tat sakhyam yatha asti tat sarvam manasi yadasti sarvam nissankocham yesha api vadati saapi pruchati sarvam. Ataha astu tatha bhavati chintayati chet aham punaha kupita iti astu kopaha aham punaha kupita asmi iti vadati. Tada maharajaha pravishati upetya tatra samipam agatya kupyasi kuvalayanayane chitrarpita cheshtaya kimeva mayi nanu tava sakshat ayam aham ananya sadharano dasaha. Kupyasi kuvalayanayane chitrarpita cheshtaya kimeva mayi nanu tava sakshad ayam aham ananya sadharano dasaha. Kupyasi kuvalayanayane chitrarpita cheshtaya
अत्र समासेषु सन्धिः अनिवार्यम् अतः तत् चित्र अर्पित तथा तद् उचित योग्यं न भवति चित्र अर्पित चेष्टया किम् एवम् अयि तत्र पदत्रयमस्ति किम् एवम् अयि अयि इति संबोधनम् हे इति वदामः खलु ननु तव साक्षात् अयम् अहम् अनन्य साधारणो दासः अत्र साक्षात् अयम् अहम् अनन्य साधारणो दासः आर्या छन्दः वदति कुवलयनयने भिन्न भिन्न संबोधनैः तम् उद्दिश्य वदति कुवलयनयने चित्रार्पित चेष्टया किम् क्षम्यताम् अयि इति पूर्वमेव योजयितुं शक्यते अयि सः मालविकाम् उद्दिश्य वदति अयि कुवलयनयने चित्रार्पित चेष्टया किम् एवं कुप्यसि किम् एवं कुप्यसि ननु तव अयम् अहम् अनन्यसाधारणः दास साक्षात् अनन्यसाधारणः दासः ननु तव साक्षादयम् इति अस्ति तत्र अयम् अहम् अयमहम् तथैव स्वीकर्तुं शक्यते अयमहम् साक्षात् अनन्यसाधारणो दासः सः वदति ओ लोटस् ऐड् वन् दट् यू गेट् आङ्ग्री वित् मी फार् एन् आक्षन् रिप्रेसेण्टेड् इन् अ पिक्चर् श्योर्लि हियर् ऐ एम् इन् पर्सन् युवर् सर्वेण्ट् एक्स्क्लूसिव्लि डिवोटेड् टु यू अस्तु अयि कुवलयनयने हे कमलाक्षि हे कमलेक्षणे तस्य आयताक्षि दीर्घ लोचने लोचना आयत् कमलनयन कुवलयनयने कुवलय इस् आक्चुलि नाट् लोटस् कुवलय इस् इट्स् दट् ब्लूम्स् इन् द ईवनिङ्ग् अट् नैट् बट् ईवन् दट् इस् लैक् ब्लू लोटस् इन् कन्नडा इट्स् काल्ड् कन्नैदिले एवं बट् ईवन् दट्स् अ वेरि ब्यूटिफुल् फ्लवर् आल्मोस्ट् लैक् लोटस् द पेटल्स् आर् लैक् दट् अतः कुवलयनयने एवं कुवलयाक्षि कमलाक्षि इत्यपि वक्तुं शक्यते चिन्ता नास्ति चित्रार्पितचेष्टया चित्र अर्पितचेष्टया चेष्टा इत्युक्ते का किं कृतवती सा चित्रे महाराजः इरावतीं प्रीत्या अवलोकयन् आसीत् तद्दृष्ट्वा एषा कुपिता अस्ति अतः चित्रार्पितचेष्टया किम् एवं कुप्यसि किमर्थं केन कारणेन इत्युक्ते मह्यं कुप्यसि इति मम विषये किमर्थं कोपः तत्तु केवलं चित्रम् ननु तव साक्षात् अहं भवत्याः पुरतः साक्षात् मूर्तिमान् एव अस्मि साक्षात् अहं कीदृशः अहम् अयमहम् इति तत्र किञ्चित् विशेषरूपेण वदति अहं सामान्यः न तादृश महाराजः अहं तथापि अयमहम् एषः अनन्यसाधारणो दासः तव भवत्याः अनन्यसाधारणो दासः एतादृश दासं कुत्रापि न दृष्टवती भवती पूर्वं तादृशः दासः इत्युक्ते केवलं भवत्याः दासः अन्यासां न इत्यपि भवति अनन्यसाधारणः इत्युक्ते एक्स्ट्राआर्डिनरी सर्वेण्ट् तत्र चित्रार्पितचेष्टा इत्युक्ते तदेकचित्ततया सा चित्रं पश्यति खलु अतः किमर्थं चित्रं दृष्ट्वा मम विषये कुप्यसि तव प्रत्यक्षतया तव पुरतः प्रत्यक्षतया एव स्थितः अस्मि अनन्तरम् अहं कः भवत्याः दासः दासानुदासः अहम् इति वदति
सर्वे एवमेव खलु प्रीति यदा विवाह पूर्वं सर्वे एवं एतत् सर्वं वदन्ति अनन्तरं किं भविष्यति वयं न जानीमः अत्रापि प्रायः तथैव अस्तु अग्रे पश्यामः बकुलावलिका महाराजं दृष्ट्वा जयतु भर्ता महाराजस्य विक्ट्री टु द लॉर्ड एवं वदति मालविका इदानीम् इतोपि सा लज्जाम् अनुभवति यतः सा यद् उक्तवती यदि महाराजः श्रुतवान् स्यात् मम विषये किं चिन्तयति इति तस्याः मनसि आत्मगतं स्वमनसि वदति कथं चित्रगतो भर्ता मया असूयितः किम् एकस्मिन् क्षणे मम मनसि ईदृशी लघुभावना आगता महाराजस्य विषये पश्यतु सः कथम् अस्ति कथं चित्रगतो भर्ता मया असूयितः मया एतादृशभावनाः व्यक्ताः एवम् अहं प्रकटितवती तत् न करणीयम् आसीत् इति तस्याः मनसि सव्रीडवदनाञ्जलिं करोति एवं सा अतीव लज्जया सव्रीडवदनाञ्जलिं अञ्जलि इत्युक्ते एवं करद्वयं यदा एवं कुर्मः तदञ्जलि भवति सव्रीडवदनाञ्जलि एवं मुखसमीपे एवम् एवं कुर्मः खलु यदा बहु लज्जा भवति तथा करोति तत्र मालविका मुग्धा इति नायिका अस्ति या अतीव सा वयसापि युवतिः अनन्तरं तस्याः मनसि तादृशी तस्याः भावनाः अपि अतीव कोमलाः अन्येषां विषये अन्यासां विषये अपि तथा अतीव मृदु स्वभावयुता नायिका मुग्धा इति तस्य लक्षणं साहित्यदर्पणे नायिका लक्षणं सर्वं विश्वनाथः स लक्षणम् उदसोदाहरणं भिन्नभिन्नकाव्यैः उदाहरणानि स्वीकृत्य तत्र प्रस्तौति अस्तु सा मालविका एवं करोति राजा मदनकातर्यं निरूपयति मदनता तस्याः समीपे इदानीम् अस्ति मदनकातर्यम् इत्युक्ते कामविकारः तस्यापि भिन्नभिन्नभावाः तस्य मनसि अपि इट्स् आल्मोस्ट् नर्वस्नेस् नर्वस्नेस् कास्ड् बै लव् कारणं तदेव विदूषकः इत्युक्ते अत्र किं विदूषकस्य वाक्येन महाराजः कथम् आसीत् इति ज्ञायते मदनकातर्यं निरूपयति इत्युक्ते इदानीं मालविका अत्र साक्षात् पुरतः अस्ति सा कथम् अस्ति अतीव व्रीडा इत्युक्ते लज्जा सा एवम् अञ्जलि एवं मुखं स वदनाञ्जलिं करोति इति एवं करोति मुखहस्तद्वयं तां दृष्ट्वा अपि महाराजः किमपि न करोति अतः सः अपि सम्भ्रान्तः अतः विदूषकः पृच्छति किं भवान् उदासीनैव उदासीना इत्युक्ते निरुत्साहः एतावत्पर्यन्तं भवान् मालविका दर्शने स्पर्शने मेलने कातरः पर्युत्सुकः आसीत् इदानीं किमर्थम् इण्डिफ्रेण्ट् इत्यपि भवति इदानीं तत् सर्वं किम् अभवत् उदासीन इव किम् इत्युक्ते किमर्थम् एवं किम् इदानीम् एवं किमर्थं निरुत्साहं प्रदर्शयसि राजा वदति अविश्वसनीयत्वात् सख्याः ते पुनः सख्या अस्ते सखी अस्ति खलु एषा अविश्वसनीयत्वात् एषा because she is found to be she cannot be trusted etavat paryantam evameva khalu iti agre vadati yeshaha it's kaku iti vadamah kaku is a it's mainly shown by the swara by the intonation like voice modulation
अविश्वसनीयत्वात् इत्युक्ते व्हाट एल्स कैन आई डू सो मेनी इंस्टेंसेस हैव बीन डिसीव्ड एवं वदति सा विषादेन निराशा भावना एवं अस्ति विदूषक मा तावदत्र भवत्याम तव विश्वासः एवं न करणीयम् एषा तु अतीव मुग्धा नायिका एषा अत्र भवत्याम मालविकायां तव अविश्वासः मा मा इत्युक्ते अत्र मास्तु एषा तु मुग्धा अति अतीव मुग्धा अस्ति एतस्याः विषये किमर्थं तथा वदति किमर्थं तथा वदति इति प्रश्नः अपि भवति तथा मास्तु इत्यपि भवति यदि प्रश्नः अस्ति महाराजः तस्य उत्तरं वदति किमर्थं सः तथा चिन्तितवान् इति श्रूयतां पथि नयनयो स्थित्वा स्वप्ने तिरो भवति क्षणात् सरति सहसा बाह्वोर्मध्यं गताप्यबलासति मनसिजरुजा क्लिश्यस्यैवं समागममायया कथमिव सखे विश्रब्दं स्यादिमां प्रतिमे मनः प्रश्नं पृच्छति कथं वा मम मनः एवं तस्यां विश्वासं प्रकटयेत् पथि नयनयो स्थित्वा स्वप्ने तिरो भवति क्षणात् सरति सहसा बाह्वोर्मध्यं गताप्यबला सति मनसिजरुजा क्लिष्टस्यैवं तत्र पाठान्तरः अस्ति क्लिष्टस्यैवं समागममायया कथमिव सखे विश्रब्दं स्यादिमां प्रतिमे मनः अन्वयं वदामि मन्दं वदम् अत्र बहु पदानि सन्ति हरिणी इति वृत्तम् एतस्य नाम हरिणी इति अत्र सामान्यतः पदच्छेदः यतिः इति विरामस्थानं द पास् दट् यु टेक् इट् ईस् 6, 4 and 7 तत्र लक्षणं नसमरसलागः न समरसलागः षड् वेदैर्हयैर् हरिणीमता इति षट् वेदैः हयैः षट् इति प्रथमं षड् अक्षराणि वेद दिस् सिग्निफैस् 4 चत्वारः वेदाः खलु षड् वेदैः हयैः हय रेप्रेसेण्ट् 7 हार्सेस् आफ् द सन् आदित्य इत्युक्ते द्वादश भवन्ति हय इत्युक्ते सप्त भवन्ति षड् वेदैर्हयैः हरिणीमता इति सो इट्स अत्र सप्तदश अक्षराणि सन्ति न यतिः स्वीकरणीयम् इत्येव नियमः न यदि स्वीकर्तुम् इच्छन्ति इट् आर् इट् केन् बि 10+7 आल्सो आर् 6, 4 and 7 पथि नयनयो स्थित्वा एवमपि पठितुं शक्यते किमर्थं यति विषये ज्ञातव्यम् इत्युक्ते पथि नयनयो स्थित्वा स्वप्ने एवं तद् सम्यक् न भवति अतः सत्यं स्वप्ने पर्यन्तं भवति पथि नयनयो स्थित्वा स्वप्ने तिरो तत्र पुनः श्वासं स्वीकृत्य तथा न करणीयं यदि इच्छन्ति दश अनन्तरं सप्त अक्षराणि अथवा षड् अक्षराणां नन्तरं पुनः चत्वारः अनन्तरं सप्त तथा पथि नयनयो स्थित्वा स्वप्ने तिरो भवति क्षणात् सरति सहसा बाह्वोः मध्यं विसर्गरेफ बाह्वोः मध्यं गता अपि अबला सति गताप्यबला सति गता अपि अबला सती मनसिजरुजा क्लिष्टस्य एवं वृद्धिसन्धिः मनसिजरुजा क्लिष्टस्य एवं सत्यं क्लिष्टस्य स्वस्य विषये विशेषणं क्लिष्टस्य एवं समागममायया कथं इव सखे विश्रब्दं स्यात् इमां स्यादिमां स्यात् इमां प्रति मे मनः
तत्र गताप्यबला सती इति अस्ति, गतापि सखीतव, छन्द छन्दोभङ्गः न भवति, अतः पाठान्तरे अपि अन्यत् भवतां अन्य पुस्तकेषु अन्यत् अस्ति चेत् चिन्ता मास्तु, उभयत्र कदाचित् इन् द फुट् नोट् दे वुड् हाव् गिवन् दट् दिस् इट् केन् बि गतापि सखीतव एवं भवति. मम पुस्तके गतापि सखीतव इति अस्ति, अत्र प्रायः गताप्यबला सति इति अस्ति, उभयत्र अर्थः अस्ति एव. अस्तु, अन्वयं पश्यामः. मन्दं मन्दं वदामि, द्विवारं वदामि. सखे चतुर्थपादे अस्ति खलु, सखे. यदि सखी तव तथा अस्ति चेत् तदनन्तरं द्वितीयपदम् इति, तव सखी इति स्वीकुर्वन्तु, नो चेत् सखे. नयनयोः पथि स्थित्वा, अनन्तरम् अत्रापि प्रथमपादे पथि नयनयो स्थित्वा स्थित्वा इत्यपि अस्ति, तत्रापि पदद्वयम् अक्षरद्वयमेव, स्थित्वा स्वप्ने, पुनः स्थित्वा इति कदाचित् कुत्रचित् अस्ति. सखे नयनयोः पथि स्वप्ने स्थित्वा क्षणात् तिरोभवति, तद् एकवाक्यम् इति स्वीकर्तुं शक्यते. सखे नयनयोः पथि स्वप्ने स्थित्वा क्षणात् तिरोभवति. यदि भवतां पुस्तके गतापि सखी तव इति अस्ति चेत् सखे तव सखी नयनयोः पथि स्थित्वा स्थित्वा क्षणात् तिरोभवति, क्लेशः नास्ति तत्र. अनन्तरं बाह्वोः मध्यं गतापि, बाह्वोः मध्यं गतापि अबला सती सहसा सरति, तस्य एकैकमपि कार्यं, कार्यम् इत्युक्ते तस्याः प्रतिक्रिया, कार्यं न प्रतिक्रिया. बाह्वोः मध्यं गतापि अबला सति सहसा सरति, एवं समागममायया क्लिष्टस्य, एवं समागममायया मनसिजरुजा क्लिष्टस्य, मनसिजरुजा क्लिष्टस्य मे मनः इमां प्रति, स्यादिमाम् इति अस्ति खलु, इमां प्रति कथमिव स्यात्. पुनरेकवारं वदामि, सखे नयनयोः पथि स्वप्ने स्थित्वा क्षणात् तिरोभवति, बाह्वोः मध्यं गतापि अबला सति सहसा सरति, एवं समागममायया मनसि जरुजा क्लिष्टस्य मे मनः इमां प्रति कथं, कौ विश्रब्दं न उक्तवती तदा, कथं विश्रब्दम् इव स्यात्, अन्ते मे मनः इमां प्रति कथं विश्रब्दम् इव स्यात्. अस्तु, मन्दं मन्दं पश्यामः. किमर्थं तस्याः विषये विश्वासः नास्ति इति वदति, आङ्ग्लानुवादं पश्यामि अनन्तरं पश्यामः. हेविङ्ग् स्टूड् इन् अ ड्रीम् वितिन् द रेञ्ज् आफ् मै ऐस्, पूर्वं कुत्र आसीत् तयोः मेलनं कुत्र अभवत्, अशोकवृक्षस्य समीपे. Within the range of my eyes, Malavika was there. Your friend vanished in a moment. Tada kim abhavat, Iravati agatavati, tam drishtva bhitya bakulavalika tatha Malavika dve api tataha palayana palayitavatyo. And though clasped within the arms that the king is going to embrace her, she slips off at once. एवमेव सा तस्य वशे न आगच्छति,
हौ पासिबली देन ओ फ्रेंड विदूषकम् उद्दिश्य वदति ओ फ्रेंड कैन माय माइंड दैट विच दैट मीन्स माय माइंड विच इज टॉर्मेंटेड बाय लव विद सच डेल्यूजन ऑफ यूनियन फील कॉन्फिडेंस इन हर आशयः किमर्थम एवं करोषि इति पृच्छति भवान् किमर्थम न करोमि पश्यतु तस्य कारणम् एवम् अस्ति इति वदति सः तत्र स्थगयामः अत्र प्रश्नः अस्ति चेत् कुवलय लिल्ली इत्यपि वदन्ति अगेन द लिल्ली देयर आर सो मेनी वेराइटीज नास्ति वै तत् कुप्यसि कुवलय नयने somebody is telling that it is not there seems omitted तत् पृच्छामि यतः अहम् अत्र यदागच्छति तत्सर्वं तथैव अस्ति इति भावयामि अतः यदि नास्ति एकवारं पृच्छामि तत् किम् इति अस्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांति। धन्यवादाः शुभरात्रि।